ஸ்ரீமன் நாராயணியம் தசகம் 1 பகவன் மகிமா சாந்திரா ராகம் சாந்திரா மெட்டு. சாந்திரானந்தாவபோதாத்மகம் அனுபமிதம் காலதேசாவதிभ्याம் சாந்திரானந்தாவபோதாத்மகம் அனுபமிதம் காலதேசாவதிभ्याம் निर्मुक्तं नित्यमुक्तं निगमशतसहस्रेण निर्भास्यमानं निर्मुक्तं नित्यमुक्तं निगमशतसहस्रेण निर्भास्यमानम् अस्पष्टं दृष्टमात्रे पुनरुरुपुरुषार्थात्मकं ब्रह्मतत्त्वम् अस्पष्टं दृष्टमात्रे पुनरुरुपुरुषार्थात्मकं ब्रह्मतत्त्वं तत्थावद् भाति साक्षात् गुरुपवनपुरे हन्तभाग्यं जनानां तत्तावद् भाति साक्षात् गुरुपवनपुरे हन्तभाग्यं जनानां सान्द्रानन्दावबोधात्मकमनुपमितं कालदेशावधिभ्यां निर्मुक्तं नित्यमुक्तं निगमशतसहस्रेण निर्भास्यमानम् अस्पष्टं दृष्टमात्रे पुनरुरुपुरुषार्थात्मकं ब्रह्मतत्त्वं तत्तावद् भाति साक्षात् गुरुपवनपुरे हन्तभाग्यं जनानाम्। एवं दुर्लभ्यवस्तुन्यपि सुलभतया हस्तलब्धेयधन्यत् एवं दुर्लभ्यवस्तुन्यपि सुलभतया हस्तलब्धेयधन्यत् तन्वा वाचा धिया वा भजति पदजनः क्षुद्रतैव स्फुटेयं तन्वा वाचा धिया वा भजति भतजनः क्षुद्रतैव स्फुटेयम्। एते तावद्भयं तु स्थिरतरमनसा विश्वपीडापहत्यै एते तावद्वयं तु स्थिरतरमनसा विश्वपीडापहत्यै निःशेषात्मानमेनं गुरुपवनपुराधीशम् एवाश्रयामः निःशेषात्मानमेनं गुरुपवनपुराधीशमेवाश्रयामः। एवं दुर्लभ्यवस्तुन्यपि सुलभतया हस्तलब्धेयधन्यत् तन्वा वाचा धिया वा भजति बतजनः क्षुद्रतैव स्फुटेयम्। एते तावद्भयं तु स्थिरतरमनसा विश्वपीडापहत्यै निःशेषात्मानमेनं गुरुपवनपुराधीशमेवाश्रयामः। सत्त्वं यत्तत्पराभ्याम् अपरिकलनतो निर्मलं तेन तावत् सत्त्वं यत्तत्पराभ्याम् अपरिकलनतो निर्मलं तेन तावत् भूतैर्भूतेन्द्रियैस्ते वपुरिति बहुशः श्रूयते व्यासवाक्यं भूतैर्भूतेन्द्रियैस्ते वपुरिति बहुशः श्रूयते व्यासवाक्यं। तत्स्वच्छद्वाक्त्यधच्छादित परसुखचिद्गर्भनिर्भासरूपं त्वत्सच्चद्वात्यदच्छादित परसुखचिद्गर्भनिर्भासरूपं तस्मिन् धन्या रमन्ते श्रुतिमतिमधुरे शुग्रहे विग्रहे ते तस्मिन् धन्या रमन्ते श्रुतिमतिमधुरे सुग्रहे विग्रहे ते। सत्त्वं यत्तत्पराभ्याम् अपरिकलनतो निर्मलं तेन तावत् भूतैर्भूतेन्द्रियैस्ते वपुरिति बहुशः श्रूयते व्यासवाक्यं। तत्स्वच्छत्वात्यदच्चादित परसुखचिद्गर्भनिर्भासरूपं तस्मिन् धन्या रमन्ते श्रुतिमतिमधुरे शुग्रहे विग्रहे ते। निष्कम्पे नित्यपूर्णे निरवधि परमानन्दपीयूषरूपे। निष्कम्पे नित्यपूर्णे निरवधि परमानन्दपीयूषरूपे निर्लीनानेकमुक्तावलिशुभगतमे निर्मलब्रह्मसिन्धौ। निर्लीनानेकमुक्तावलिशुभगतमे निर्मलब्रह्मसिन्धौ। कल्लोलोल्लासतुल्यं खलु विमलतरं सत्त्वमाहुस्तदात्मा। कल्लोलोल्लासतुल्यं खलु विमलतरं सत्त्वमाहुस्तदात्मा। कस्मान्नो निष्कलस्त्वं सकल इति वचस्त्वत्कलास्वेव भूमन्। कस्मान्नो निष्कलस्त्वं सकल इति वचः त्वत्कलास्वेव भूमन्। निष्कम्पे नित्यपूर्णे निरवधि परमानन्दपीयूषरूपे निर्लीनानेकमुक्तावलिशुभगतमे निर्मलब्रह्मसिन्धौ। कल्लोलोल्लासतुल्यं खलु विमलतरं सत्त्वमाहुस्तदात्मा। कस्मान्नो निष्कलस्त्वं सकल इति वचः त्वत्कलास्वेव भूमन्। निर्व्यापारोऽपि निष्कारणमज भजसे यत्क्रियामीक्षणाख्यां। निर्व्यापारोऽपि निष्कारणम् अज भजसे यत्क्रियाम् ईक्षणाख्यां। तेनैवोदेति लीना प्रकृतिरसति कल्पापि कल्पादिकाले। तेनैवोदेति लीना प्रकृतिरसति कल्पापि कल्पादिकाले। तस्याः संशुद्धमंशं कमपि तमतिरोधायकं सत्त्वरूपं। तस्याः संशुद्धमंशं कमपि तमतिरोधायकं सत्त्वरूपं। सत्त्वं धृत्वा ददासि स्वमहिमविभवाकुण्ठ वैकुण्ठरूपं। सत्त्वं धृत्वा ददासि स्वमहिमविभवाकुण्ठ वैकुण्ठरूपं। निर्व्यापारोऽपि निष्कारणम् अज भजसे यत्क्रियाम् ईक्षणाख्यां। तेनैवोदेति लीना प्रकृतिरसति कल्पापि कल्पादिकाले। तस्याः संशुद्धमंसं कमपि तमधिरोधायकं सत्त्वरूपं। सत्त्वं धृत्वा ददासि स्वमहिमविभवाकुण्ठ वैकुण्ठरूपम्। तत्ते प्रत्यग्रधाराधर ललितकलायावली केलिकारं। तत्ते प्रत्यग्रधाराधर ललितकलायावली केलिकारं। लावण्यस्यैकसारं सुकृतिजनदृशां पूर्णपुण्यावतारं। लावण्यस्यैकसारं सुकृतिजनदृशां पूर्णपुण्यावतारं। लक्ष्मीनिःशङ्गलीला निलयनममृतस्यन्द सन्दोहमन्तः। लक्ष्मीनिःशङ्गलीला निलयनममृतस्यन्द सन्दोहमन्दः। सिञ्चत्सञ्चिन्तकानां वपुरनुकलये मारुतागारनाथ। सिञ्चत्सञ्चिन्तकानां। वपुरनुकलये मारुतागारनाथ तत्ते प्रत्यग्रधाराधर ललितकलायावली केलिकारं लावण्यस्यैकसारं सुकृति जनदृशां पूर्णपुण्यावतारं लक्ष्मीनिःशङ्गलीला निलयनममृतस्यन्द सन्दोहमन्तः सिञ्चत्सञ्चिन्तकानां वपुरनुकलये मारुताघरनाद मारुताघरनाथ। कष्टा ते सृष्टिचेष्टा बहुतर भवखेदावह जीवभाजां कष्टा ते सृष्टिचेष्टा बहुतर भवखेदावह जीवभाजाम् इत्येवं पूर्वमालोचितमजितमया नैव मध्याभिजाने इत्येवं पूर्वमालोचितम् अजितमया नैव मध्याभिजाने। नो चेज्जीवाः कथं वा मधुरतरमिदं त्वत्वपुश्चिद्रसार्द्रं नो चेज्जीवाः कथं वा मधुरतरमिदं त्वद्वपुश्चिद्रसार्द्रं नेत्रैः श्रोत्रैश्च पीत्वा परमरससुधाम्बोधि पूरे रमेरन् नेत्रैः श्रोत्रैश्च पीत्वा परमरससुधाम्बोधिपूरे रमेरन्। कष्टा ते सृष्टिचेष्टा बहुतर भवखेदावह जीवभाजाम् इत्येवं पूर्वमालोचितमजितमया नैव मध्याभिजाने। नो चेज्जीवाः कथं वा मधुरतरमितं त्वत्वपुश्चिद्रसार्द्रं नेत्रैः श्रोत्रैश्च पीत्वा परमरससुधाम्बोधि पूरे रमेरन्। नम्राणां सन्निधत्ते सततमपि पुरस्तैः अनभ्यर्थितान् अपि नम्राणां सन्निधत्ते सततमपि पुरस्तैः अनभ्यर्थितानपि अर्थान् कामानजस्रं वितरति परमानन्दसान्द्रां गतिं च अर्थान् कामानजस्रं वितरति परमानन्दसान्द्रां गतिं च। इत्थं निःशेषलभ्यो निरवधिकबलः पारिजातो हरे त्वम् इत्थं निःशेषलभ्यो निरवधिकफलः पारिजातो हरे त्वं क्षुद्रं तं शक्रवाटी द्रुममभिलषति व्यर्थमर्थिव्रजोऽयं क्षुद्रं तं शक्रवाटी द्रुममभिलषति व्यर्थमर्थिव्रजोऽयं। नम्राणां सन्निधत्ते सततमपि पुरस्तैः अनभ्यर्थितानपि अर्थान् कामानजस्रं वितरति परमानन्दसान्द्रां गतिं च। इत्थं निःशेषलभ्यो निरवधिकफलः पारिजातो हरे त्वं क्षुद्रं तं शक्रवाटी द्रुममभिलषति व्यर्थमर्थिव्रजोऽयम्। कारुण्यात् काममन्यं ददति खलु परे स्वात्मतस्त्वं विशेषात् कारुण्यात् काममन्यं ददति खलु परे स्वात्मतस्त्वं विशेषात् ऐश्वर्यादीशतेऽन्ये जगति परजने स्वात्मनोऽपीश्वरस्त्वम् ऐश्वर्यादीशतेऽन्ये जगति परजने स्वात्मनः अपीश्वरस्त्वं। त्वय्युच्चैः आरमन्ति त्वय्युच्चैरारमन्ति प्रतिपदमधुरे चेतनास्फीतभाग्याः। त्वय्युच्चैरारमन्ति प्रतिपदमधुरे चेतनास्फीतभाग्याः त्वं चात्मा राम एवेत् यथुलगुणगणाधार शौरे नमस्ते। त्वं चात्मा राम एवेत् यतुलगुणगणाधार शौरे नमस्ते। कारुण्यात् काममन्यं ददति खलु परे स्वात्मतस्त्वं विशेषात् ऐश्वर्यादीशतेऽन्ये जगति परजने स्वात्मनोऽपीश्वरस्त्वं। त्वय्युच्चैरारमन्ति प्रतिपदमधुरे चेतनास्फीतभाग्याः त्वं चात्मा राम एवेत्यदुलगुणगणाधार शौरे नमस्ते। ऐश्वर्यं शङ्करादीश्वरविनियमनं विश्वतेजोहराणाम् ऐश्वर्यं शङ्करादीश्वरविनियमनं विश्वतेजोहराणां तेजःसंहारि वीर्यं विमलमपि यशः निःस्पृहैश्चोपगीतं तेजःसंहारि वीर्यं विमलमपि यशो निःस्पृहैश्चोपगीतम्। अङ्गासङ्गा सदा श्रीः अखिलविदसि न क्वापि ते सङ्गवार्ता अङ्गासङ्गा सदा श्रीः अखिलविदसि न क्वापि ते सङ्गवार्ता तद्भातागारवासिन् मुरहर भगवच्छब्दमुख्याश्रयोऽसि तद्भातागारवासिन् मुरहर भगवच्छब्दमुख्याश्रयोऽसि। ऐश्वर्यं शङ्करादीश्वरविनियमनं विश्वतेजोहराणां तेजःसंहारि वीर्यं विमलमपि यशो निःस्पृहैश्चोपगीतम्। अङ्गाशङ्गा सदा श्रीः अखिलविदसि न क्वापि ते सङ्गवार्ता त्वद्भादागारवासिन् मुरहर भगवच्छब्दमुख्याश्रयोऽसि। श्रीहरये नमः।